शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्या पारिषद्यः परशतम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाशये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रं कल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। किमेकं देवतं लोके किं व्यापयेकं परायणं स्तुवन्तकं कर्मचन्तः प्राप्नुयुर्मानवा शुभम्। को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच। जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततो स्थितः। तमेव चार्चया नित्यं भक्त्या पुरुषम् अव्यमं ध्यानं स्तुवन्नमस्यं च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षस्तुवन्नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरच्चरणैः सदा। परमं यो महत्तेज परमं यो महत्तपः परमं यो महाब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं देवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नामान सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदया तस्य शान्तर्येथ विनिजोतये। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरीति बीजम् देवकी नन्दनः षष्ठेति शक्तिः उद्भवः शोभणो देव इति परमो मन्त्रः। शङ्खभृन्नन्दकी चक्रीति कीलकम् शाङ्गधन्वा गदाधरेति अस्त्रम् रथाङ्गपाणि रक्षोभ्य इति नेत्रम् त्रिसामा सामगा सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः। ध्यानम्। क्षीरोधन्वत्प्रदेशे शुचिमणिविलसत्सैक्तकैमौक्तिकानां मालाकृलिप्ता सन्तः स्फटिकमणिनिर्भयभौक्तिकर्मण्डिताङ्गः शुभ्रैरभ्रैरद्भ्रैरूपवर्जितः मुक्तपीयूषवर्षः आनन्दीनः पुनयादरिन्लिङ्गदा शङ्खपाणिर्मुकुन्दः भूपादो यस्य नाभिर्वेदसुरनिलश्च चन्द्रः सूर्योच्च नेत्रे कर्णावाशशिरोद्योर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यै चित्रं रं रम्यते तं त्रिभुवं विपुषं विष्णुमीशं नमामि। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोदभासिताङ्कम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णु शिरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनं बुधश्यामं मायताक्षमलङ्कृतं चन्द्रनानं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु भूतकृद्भूतभवद्भावो भूतात्मा भूतभावनः पूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहविपु श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थाणुर्भूताधिनिर्वव्यः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरदित्यः पुष्कराक्षो महास्वनः अनाधिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुसत्त्वष्टास्थविष्टस्त्वविरो ध्रुवः अगार्य शाश्वतो कृष्णो लोहिताक्ष प्रतर्धनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमः अनुत्तमो दुराधर्षः कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्यहः सर्वदर्शनः अज सर्वेश्वर सिद्धि सिद्धि सर्वादिरुच्यतः वृषाकपरमेयात्मा सर्वयोग विनिःसतः वसुर्वसुमना सत्य समात्मा सम्मितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिश्रवः अमृत शाश्वत स्थाणुर्वरारोहो महातपः सर्वग सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदव्यदिव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्युश्च चतुर्धृश्च चतुर्भुजः भ्राजिष्णुभोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामन प्रंशुर्मोघः शुचिरूजितः अतीन्द्र सङ्ग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रयो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देशवपु श्रीमान् अमेयात्मा महादिधृक्। महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः। मरीचर्दर्मनोहंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मश्नः शास्ता विश्रुतात्मा सुरार्यः। गुरु गुरुत्तमो धाम सत्य सत्य पराक्रमः। निमिषो अनिमिषस्त्रग्वी वाचस्पतिरुदारिदः। अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृत्तः सम्प्रमर्दनः। अह संवर्तको वह्निर्निलो धरणीधरः। सुप्रसाद प्रसन्नात्मा विश्वदृग्विश्वभुग्विभु। सत्कर्ता सत्कृतः साधु जन्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टाशिष्टकुच्छुचि। सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः। वृषाहि वृषभो वृष्णु वृष्पर्वा वशोधरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदा वसुः। नैकरूपो बृहद्रूपशिपिविष्ट प्रकाशनः। ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः। ऋग्दा स्पष्टाक्षरो मन्त्र चन्द्रांशु भास्कर द्युतिः। अमृतांशुद्भवो भानु शशिबिन्दु सुरेश्वरः। औषध जगतः सेतु सत्यधर्म पराक्रमः। भूतभव्य भवन्नाथः पवनः पवनो नलः। कामः कामकृत्कान्तः कामः कामप्रदा प्रभु। युगादिकृत युगावर्तो नैकमायो महाशनः। अदृश्यो अव्यक्तरूपः च सहस्रजित् अनन्तजित्। इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहु महीधरः। अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः। अपानिधि अधिष्ठानम् अप्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्धरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः। अशोकः तारणः तारः शूरः शौरिजनेश्वरः। अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत्। महरिद्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः शर्भो भीमः सम्यग्गो हविहरि। सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिजः। विक्षरो रोहितो मार्गो हेतु दामोदरो सः। महीधरो महाभागो वेगवानमिताशनः। उद्भव क्षोभणो देवः श्रीगर्भ परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुह। व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः। परिधि परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो अनयः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु। हिरण्यगर्भः शत्रुघ्न व्याप्तो वायु अधोक्षजः। ऋतुः सुदर्शन काल परमेष्टि परिग्रह। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावर स्थाणुः प्रमाणं बीजमव्यवम्। अर्थो अनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णः स्थविष्ठो अभूत् धर्मयूपो महामख। नक्षत्रनेमि नक्षत्री क्षमक्षाम समीहनः। यज्ञ इज्जयो महेजयश्च क्रतु सत्रं सतां गति। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदा सुहृत्। मनोहरोजित क्रोधो वीरबाहु विदारणः। स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो घनेश्वरः। धर्मगुप्धर्मकृत् धर्मी सत्सत्क्षरम् अक्षरम्। अविज्ञाता सहस्रांशु विधाता कृतलक्षणः। गभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरु। उत्तरो गोपति गोप्ता ज्ञानगम्य पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः। सोमपो मृतपः सोमः पुरुजित् पुरुषोत्तमः। विनयो जयो सत्यसन्धो दाशराः सात्वतां पतिः। जीवो विनयति साक्षी मुकुन्दो अमितविक्रमः। अम्बोनिधिः अनन्तात्मा महोदधीशयान्तकः। अजो महार्य स्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः। त्रिपदः त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत्। महावराहो गोविन्दः सुषेणः कनकाङ्कदी। गृहो गम्भीरो गहनो गुप्तः चक्रगदाधरः। वेदस्वाङ्गो अजितकृष्णो दृढसङ्कर्षणो अच्युत। वर्णो वार्णो वृक्षः पुष्कराक्षो महामनः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्य सहिष्णु गतिसत्तमः। सुधन्वा खण्डपरशुः दारुणो द्रविणप्रदः। दिवः स्पृक् सर्वदिग्व्यासो वाचस्पतिः अयोनिजः। त्रिसामासामघासाम निर्वाणं भेजशं भिषक्। सन्न्यासकृत् शम शान्तो निष्ठा शान्तिपरायणम्। शुभग शान्तिदः सृष्ट कुमुदः कुवलेशयः। गोहितो गोपति गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृत् शिवः। श्रीवत्सवक्ष श्रीवास श्रीप्रति श्रीमताम्बरः। श्रीदः श्रीशः श्रीनिवास श्रीनिधि श्रीविभावनः। श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः। स्वक्ष स्वङ्ग शतानन्दो नन्दिज्योति गणेश्वरः। विजयात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः। उदीर्ण सवृत्चक्षु अनिश शाश्वशिरः। भूषयो भूषणो भूति विशोकशोकनाशनः। अचिर्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो अप्रतिरथ प्रद्युम्नो अमितविक्रमः। कालनेमिह वीरः शूरः शौर्यजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः। कामदेवः कामपालः कामी कान्तः कृतागमः। अनिर्दिश्वपुः विष्णुः वीरो अनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः। ब्रह्मवित् ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाकृतु महायज्वा महायज्ञो महाहविः। स्तव्य स्तव्य प्रियस्तोत्रं स्तुति स्तोतारणप्रियः। पूर्णः पूर्यता पुण्यः पुण्यकीर्ति अनामयः। मनोजवः तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसु वसुमनाहवि। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वासु निलयो अनिल। दर्पः दर्पदो दृप्तो दुर्धरो अथापराजितः। विश्वमूर्तिः महामूर्तिः दीप्तमूर्तिः अमूर्तिमान्। अनेकमूर्तिः अव्यक्तः शतमूर्तिः सनातनः। एको नैकः सवः कः किं यत् तत्पद्मनुत्तमम्। लोकबन्धुः लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गः चन्दनाङ्गदी। वीरः विषमः शून्यो धृताशी अचलः अचलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक्। सुमेधा मेधजो धन्य सत्यमेधाधराधरः। तेजो वृषोद्युतिधरः सर्वशस्त्रभृतां वरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्ति चतुर्बाहु चतुर्व्यूः चतुर्गतिः। चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात्। समावृतः निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः। शुभाङ्गो लोकसारङ्गः सुतन्तु तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भव सुन्दर सुन्दो रत्ननाभ सुलोचनः। अर्को वाजसना शृङ्गी जयन्ता सर्वविजयी। सुवर्णबिन्दु अभोक्षयः सर्ववागीश्वरेश्वरः। महाहृदो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दर कुन्दः पर्जन्य पावनो अनिलः। अमृतांशो मृत्वपुः सर्वज्ञ सर्वतोमुखः। सुलभ सुवृत सिद्ध शत्रुजित् शत्रुतापनः न्यग्रोधोदुम्बरो अश्वत् चाणुरान्ध्रनिषूदनः सहस्रार्ची सप्तजीवः सप्तैधा सप्तवाहनः अमूर्तिः अनघो अचिन्तयो भयकृत् भयनाशनः अनुबृहत् कृशस्थूलो गुणभृत् निर्गुणो महान् अधित्र स्वधृत स्वास्य प्राङ्गवंशो वंशवर्धनः भारभृत् कथितो योगी योगीश सर्वकामदः आश्रमः श्रमण क्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्यवान् सात्विक सत्य सत्य धर्मपरायणः अप्रियाः प्रियार्हो अर्ह प्रियकृत् प्रीतिवर्धनः विहायस्गतिः ज्योतिः सुरुचि हुतभुग्विभुः रविः विरोचन सूर्य सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजो अग्रजः अनिर्विन्नः सदामर्षि लोकाधिष्ठानम् अद्भुतः सनात सनातनमः कपिलः कपिः अव्ययः स्वस्तिद स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्र कुण्डली चक्री विक्रमी ऊर्जितशासनः शब्दातिघः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः शमिनां वरः विद्वत्मो विद्भया पुण्य श्रवण कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षण सन्तो जीवनः पर्व्यवस्थितः अनन्तरूपो अनन्तश्रीजितमन्यु भयापः चतुरत्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिभूर्भवो लक्ष्मी सुवीरो रुचिनाङ्गदः जननो जन्मादि भीमो भीम पराक्रमः अधार निलयो अधाता पुष्पहासा प्रजागरः उधर्वग सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविद् एकात्मा जन्म मृत्युजरातिगः भूर्भव स्वस्तरूतारः सविता प्रपिपात्मः यज्ञो यज्ञपति यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुग्यज्ञसाधनः यगान्तकृत् यज्ञव्यूहम् अन्नम् अन्नाद एव च आत्मयोनिः स्वयं जातो वैखान सामगायनः देवकीनन्दनस्रष्टा क्षितीक्ष पापनाशनः शङ्खभृत्नन्दकी चक्री शाङ्गधन्वा गदाधरः रथाङ्गपाणिः यशोभ्यः सर्वप्रहरणायुधः ॐ नमः इति। वनमाली गदी शाङ्की शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोर्भिरक्षतु श्रीवासुदेवोर्भिरक्षतु ॐ नमः इति। भीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम नामं सहस्रं दिव्यानाम शेषेण प्रकीर्तितं या इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुया किञ्चित् सोमुत्रे च मानवः वेदान्तगो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धस्य शूद्रसुखमवानुप्रात् धर्मार्थी प्राप्नुया धर्मम् अर्थार्थी चार्थमाप्नुयात् कामनावाप्नुयात् कर्मी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान् य सदोधाय शुचिस्तत्गतमानसः सहस्रं वासुदेवस्य नाम नामेत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेय प्राप्नोत्यनुत्तमम् भवत्यरोगो द्युतिमान् बलरूपगुणावितः रोगार्तो मुच्यते रोगद्वद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येत्तापन्न आपदः दुर्गान्यतीतरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रये मर्त्यो द्वासुदेव परायणः सर्वापापविशुद्धात्मा याति ब्रह्म सनातनम न वासुदेव भक्तानां शुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवं धीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखशान्ति श्रीधृति स्मृतिकीर्तिभिः। न क्रोधो न च मात्सर्य न लोभो नाशुभामतिः। भवन्ति कृत्पुण्यानां भक्तानां पुरुषोत्तमे। द्योसचन्दार्क नक्षत्राखं दिशो भूर्महोदधिः। वासुदेवस्य वीरेण विधृतानि महात्मनः। सुसुरासुरगन्धर्व सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रयाणि मनोबुद्धि स्वतं तेजो बलं धृतिः। सर्वागमानमाचारः प्रथमं परिकल्पते। आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः। जगम्मा जङ्गमं चेदं जगन्नारायणोद्भवम्। योगो ज्ञानं तथा साङ्ख्यं विद्या शल्पादिकर्म च। वेदा शास्त्राणि विज्ञानमेतत् सर्वजनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः। त्रीन् लोकान् व्याप्भूतात्मा भुक्ते विश्वभुगव्यः। इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं। पठेदेच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रभुमव्यमं। भजन्ति ये पुष्कराक्षं नाते यान्ति पराभवं। नाते यान्ति पराभवम्। ॐ नमः इति। अर्जुन उवाच। पद्मपत्र विशालाक्ष पद्मनाभ सुरोत्तम। भक्तानामनुरक्तानां त्राता भव जनार्दन। श्रीभगवानुवाच। यो मा नाम सहस्रेण स्तोतुमच्छति पाण्डव। सोऽहमेकेन श्लोकेन स्तुत एव न संशयः। व्यासुवाच। वासनाद्वासुदेवस्य वासितं भुवनत्रयं। सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु ते। ॐ नमः इति। पार्वत्युवाच। केनोपायेन लघुना विष्णुर्नाम सहस्रकं। पठ्येत पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वरवाच। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानने। ॐ नमः इति। ब्रह्मोवाच। नमोस्तवन्ताय सहस्रमूर्तये सहस्रपादक्षशिरोरुबाहवे। सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिणे। ॐ नमः इति। सञ्जयवाच। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः। तत्र श्रीर्विजयो भूति ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच। अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते। तेषां नित्याभियुक्तानां योगक्षेम वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां। धर्म संस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विष्णनाशिथिलाश्च भीता घोरेषु व्याशिधु वर्तमाना। सङ्कीर्तनारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियेण वा बुद्ध्यात्मना वा प्रकृतिस्वभावात्। करोमि यज्ञत् सकलं परस्मै नारायणायेति समर्पयामि। इति श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रसम्पूर्णम्। ॐ श्रीविष्णवे नमः।